महागणपति मनसा स्मरामि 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 वसिष्ठ वामदेवादिवंदित महागणपतिम्। महाकाव्य नाटकादि प्रियम् महाकाव्य नाटकादि प्रियम् मूषिकवानमोदक प्रियम् महागणपतिम् मनसा स्मरामि वसिष्ठ वामदेवादिवन्दित महागणपतिम्। ज्योति, भवती कस्मात् नृत्याभ्यासात् विरमति? मया न शक्यते, न मे नृत्यं रोचते। तर्हि किम् उद्देश्यम्? सम्यक् पठनीयं, वैद्यया भवितव्यम्, उत्तमया वैद्यया भवितव्यम्। मया नर्तक्या भाव्यं, महानर्तक्या, शिक्षिकायाः अपेक्षया अपि महानर्तक्या। गौरी, इदं स्वीकुरु, मया चिकित्सा पठनस्य प्रवेशनानुज्ञा प्राप्ता। किं ते मुगे विषादलाञ्जनम्? मम सर्वाः प्याशाः, मत् स्वप्नाः, मे भविष्यं सर्वमपि विनष्टं। मम गृहे मम परिणयचर्चा प्रचलति, अचिरादेव मम विवाहो भविष्यति। मम सर्वमपि नष्टम्। धिक्त्वा महानर्तकी, अलमलं पठनेन पठित्वा पठित्वा वैद्या भविष्यसि खलु। स्मरचिरं, त्वमपि स्त्री असि, कदापि कस्यचित् पुरुषस्य पदमाश्रित्य जीवनीया। अहं भवतीं पाककलाम् अपाठयम्, गृहभरणम् अपाठयम्, इतः परं तु विवाहः कर्तव्यः, सन्तानोत्पादनं करणीयं, तेषां परिपालनं कर्तव्यं, तावदेव। दादा, अम्बा किं कथयति? अम्बा मनुसर, तावदेव। अशोकः इति तस्य नाम। पुत्री सुप्तवती वा? आम, सुप्तवती। अशोकः कदा प्रत्यागमिष्यति? न जाने, किमपि न कथितं तेन।
हे भगवान दादा दादा अलम विषादेन चिंता मा कुरु पिता संप्रति स्वस्थ एव एषः मे भर्ता रामः आगच्छ पुत्री कुत्र सा सुप्तवती वा गौरी सापि स्त्री एव मज्जामांसयुतस्य सर्वस्यापि पुरुषस्य जननं स्त्रियः एव भवति भवत्या यत् न कर्तुं शक्तं तत् सा अवश्यं कुर्यात् सा समाजं जानीयात् तां पाठयेत् संरक्षयेत् सा अवश्यं विजयेत सा विजयेत सा पञ्जरे बन्धनीया खगोनैव यथेष्टं विहरतु स्त्री प्रकृतिरस्ति माता पत्नी पुत्री च सा विजयेत अवश्यं संरक्षणीया च